నమః. అక్షింతలు పట్టు చేతులు. ప్రథమ గంధి నా పూర్వజన్మ సుకృతము వలన నీ పాద దర్శనము నాకు కలిగింది అని పరిపరి విధాంబగా వరలక్ష్మీదేవిని స్తుతించినది. చారుమతి మేల్కొని అదంతా కళగా గుర్తించి తన కళను భర్తకు అత్తమామలకు తెలియచెప్పింది. వారు మిక్కిలి ఆనందించిన వారై చారుమతిని వరలక్ష్మీ వ్రతమును చేసుకోవలసిందని చెప్పారు. ఊరిలోని వనితలు చారుమతి కళను గురించి విన్నవారై పౌర్ణమి ముందు రాబోయే శ్రావణమాస శుక్రవారం కోసం ఎదురు చూచుతున్నారు. శ్రావణమాస శుక్రవారం రోజున చారుమతి గ్రామములోని స్త్రీలు ఉదయాన్నే లేచి తలార స్నానము చేసి పట్టు వస్త్రాలు ధరించి అందరూ చారుమతి గృహానికి చేరుకున్నారు. ఆమె గృహములో మండపము ఏర్పరిచి ఆ మండపంపై బియ్యము పోసి పంచ పల్లవాలు రావి జువ్వి మర్రి మామిడి ఉత్తరేణి మొదలగు పల్లమానించి ప్రతిష్ఠించుకున్నారు. సాధ్యమైన వారు స్వర్ణ రజిత తామ్ర మృణ్మయ మూర్తులను ప్రతిష్ఠించుకోవచ్చు. అమ్మవారిని షోడశోపచారములతో పూజించారు. భత్స్య భోజ్యాలను నివేదించారు. 9 పోగుల తోరణములను చేతికి కట్టుకున్నారు. ప్రదక్షిణ నమస్కారములు చేశారు. మొదటి ప్రదక్షిణము చేయగానే కాళ్లను అందియలు ఘల్ ఘల్లున మ్రోగాయి. రెండవ ప్రదక్షిణము చేయగానే హస్తములకు నవరత్న ఖచిత కంకణాలు ధగద్ధాయగా మానాలతో అయ్యాయి. మూడవ ప్రదక్షిణము చేయగా అందరూ సర్వాభరణ భూషితులయ్యారు. చారుమతి యొక్క వరలక్ష్మి వ్రతం ఫలితంగా ఇతర స్త్రీల యొక్క ఇల్లు ధన కనక వస్తు వాహనములతో నిండిపోయాయి. ఆయా స్త్రీల ఇళ్ల నుండి గజ తురగ రథ వాహనములు వచ్చి వారిని ఇళ్లకు తీసుకుని వెళ్ళాయి. వారంతా మార్గ మధ్యములో చారుమతిని మిక్కిలి పొగుడుతూ ఆమెకు వరలక్ష్మి కళలో సాక్షాత్కరించిన అనుగ్రహించగా ఆమె వరలక్ష్మి వ్రతముతో తామందరినీ మహాభాగ్యవంతులను చేసినదని పొగిడేది. వారంతా ప్రతి సంవత్సరం వరలక్ష్మి వ్రతము చేసి సకల సౌభాగ్యములతో సిరి సంపదలు కలిగి సుఖజీవనం గడిపేది. అనంతము ముక్తి దుందుమినాదసు పూర్ణమయే ఘుమ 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 శంఖిని నాదసువాజనుతే వేద పురాణేతి హాససు పూజిత వైదిక మార్గ ప్రదర్శయుతే జయ జయ హే మధు సూదన కామిని ధనలక్ష్మి రూపేణ పాలయ మాం. ఓం ప్రకృత్యై నమః. ఓం వికృత్యై నమః. ఓం విద్యాయై నమః. ఓం సర్వభూతహితప్రదాయై నమః. ఓం శ్రద్ధాయై నమః. ఓం విభూత్యై నమః. ఓం సురభ్యై నమః. ఓం పరమాత్మికాయై నమః. ఓం వాచ్యై నమః. ఓం పద్మలయాయై నమః. ఓం పద్మాయై నమః. ఓం శుచయై నమః. ఓం స్వాహాయై నమః. ఓం సుధాయై నమః. ఓం సుధాయై నమః. ఓం ధన్యాయై నమః. ఓం హిరణ్మయై నమః. ఓం లక్ష్మై నమః. ఓం నిత్యపుష్టాయై నమః. ఓం హిమవర్యై నమః. ఓం ఆదిత్యై నమః. ఓం దీప్తాయై నమః. ఓం రమాయై నమః. ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्षै नमः। ॐ क्रोधसम्भवायै नमः। ॐ अनुग्रहप्रदायै नमः। ॐ बुद्धायै नमः। ॐ बुद्धायै नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमूर्तायै नमः। ॐ दीप्तायै नमः। ॐ तुष्टायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्मप्रियायै नमः। ॐ पद्मास्तायै नमः। ॐ पद्माक्षे नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुखिये नमः। ధూపం. ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजनन्यै नमः। ॐ पुष्टे नमः। ॐ शिवायै नमः। ॐ शिवकर्यै नमः। ॐ सत्यै नमः। ॐ विमलायै नमः। ॐ विश्वजनन्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ प्रीतिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुक्लमाल्यम्भरायै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनिलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदारङ्गायै नमः। ॐ हरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ श्रद्धायै नमः। ॐ श्रैण्यसौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ रूपवेश्मगतानन्दायै नमः। ॐ वरलक्ष्मी नमः। ॐ वसुप्रदायै नमः। ॐ हिरण्यप्राकारायै नमः। ॐ शुभायै नमः। ॐ समुद्रतनयायै नमः। ॐ जयायै नमः। ॐ मङ्गलायै देव्यै नमः। ॐ विष्णुवक्षस्थलतितायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ प्रसन्नाक्षै नमः। ॐ नारायण समश्रितायै नमः। ॐ दारिद्र्यदंशिन्यै नमः। ॐ स्वरूपद्रावारिण्यै नमः। ॐ नवदुर्गायै नमः। ॐ महाकाल्यै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ त्रिकालज्ञानसम्प्रसन्नायै नमः। ॐ भुवनेश्वरि देव्यै नमः। श्री वरलक्ष्मी अष्टोत्तरशतनामावली सम्पूर्णम्। शरण्ये त्र्यम्बिके देवी नारायणि नमस्तुते। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके वरलक्ष्मी नारायणि नमस्तुते। नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाच्यै नमः। ॐ पद्मलयायै नमः। ॐ पद्मायै नमः। ॐ सुचयै नमः। ॐ स्वाहायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मये नमः। ॐ लक्ष्म्यै नमः। ॐ नित्यपुष्टायै नमः। ॐ विभवर्यै नमः। ॐ आदित्यै नमः। ॐ दित्यै नमः। ॐ दीप्तायै नमः। ॐ रमायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्षे नमः। ॐ क्रोधसम्भवायै नमः। ॐ अनुग्रहप्रदायै नमः। ॐ बुद्धायै नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमृतायै नमः। ॐ दीप्तायै नमः। ॐ तुष्टायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्षे नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुख्यै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालाधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ हालदजनन्यै नमः। ॐ पुष्टे नमः। ॐ शिवायै नमः। ॐ शिवकर्यै नमः। ॐ सत्यै नमः। ॐ विमलायै नमः। ॐ विश्वजनन्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ पीठिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुक्लमायम्बरायै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनिलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदारङ्गायै नमः। ॐ हरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ श्रद्धायै नमः। ॐ श्रैण्यसौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ रूपवेश्मगतानन्दायै नमः। ॐ वरलक्ष्मी नमः। ॐ वसुप्रदायै नमः। ॐ शुभायै नमः। ॐ हिरण्यप्राकारायै नमः। ॐ समुद्रतनयायै नमः। ॐ जयायै नमः। ॐ मङ्गलायै देव्यै नमः। ॐ विष्णुवक्षस्थलतितायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ नारायण समश्रितायै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ स्वरूपद्रावारिण्यै नमः। ॐ महाकाल्यै नमः। ॐ ब्रह्मविष्णुशिवात्मिकायै नमः। ॐ त्रिकालज्ञानसम्प्रसन्नायै नमः। ॐ भुवनेश्वरी देव्यै नमो नमः। ॐ श्री वरलक्ष्मी अष्टोत्तरशतनामावली सम्पूर्णम्। नमस्ते महामाये श्रीपीठे सुरपूजिते महालक्ष्मी श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमस्तुते। नमस्ते गरुडारूढे डोळासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमस्तुते। सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमस्तुते। सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ति सदा देवी महालक्ष्मी नमस्तुते। आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञानयोगसम्भूते महालक्ष्मी नमस्तुते। स्थूलसूक्ष्ममहारौद्ये महाशक्ति महाधरे महापापहरे देवी महालक्ष्मी नमस्तुते। पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशे जगन्मातः महालक्ष्मी नमस्तुते। श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्थिते जगन्मातः महालक्ष्मी नमस्तुते। महालक्ष्म्यष्टकं स्तोत्रं यः पठेत् भक्तिमन्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा। एककाले पठेत् नित्यं महापापविनाशनं। द्विकालं यः पठेर्नित्यं धनधान्यसमन्वितं। त्रिकालं यः पठेर्नित्यं महाशत्रुविनाशनं महालक्ष्मीर्नित्यं। ॐ विद्यायै नमः। ॐ सर्वभूतहितप्रदायै नमः। ॐ श्रद्धायै नमः। ॐ विभूत्यै नमः। ॐ सुरभ्यै नमः। ॐ परमात्मिकायै नमः। ॐ वाच्यै नमः। ॐ पद्मलयायै नमः। ॐ पद्मायै नमः। ॐ शुचयै नमः। ॐ स्वाहायै नमः। ॐ सुधायै नमः। ॐ धन्यायै नमः। ॐ हिरण्मयै नमः। ॐ लक्ष्मी नमः। ॐ लक्ष्मी नमः। ॐ नित्यपुष्टायै नमः। ॐ ईवार्यै नमः। ॐ आदित्यै नमः। ॐ दीप्त्यै नमः। ॐ दीप्तायै नमः। ॐ रमायै नमः। ॐ वसुधायै नमः। ॐ वसुधारिण्यै नमः। ॐ कमलायै नमः। ॐ कान्तायै नमः। ॐ कामाक्षै नमः। ॐ क्रोधसम्भवायै नमः। ॐ अनुग्रहप्रदायै नमः। ॐ बुद्धायै नमः। ॐ अनघायै नमः। ॐ हरिवल्लभायै नमः। ॐ अशोकायै नमः। ॐ अमूर्तायै नमः। ॐ दीप्तायै नमः। ॐ तुष्टायै नमः। ॐ विष्णुपत्न्यै नमः। ॐ लोकशोकविनाशिन्यै नमः। ॐ धर्मनिलयायै नमः। ॐ करुणायै नमः। ॐ लोकमात्रे नमः। ॐ पद्मप्रियायै नमः। ॐ पद्महस्तायै नमः। ॐ पद्माक्षै नमः। ॐ पद्मसुन्दर्यै नमः। ॐ पद्मोद्भवायै नमः। ॐ पद्ममुखियै नमः। ॐ पद्मनाभप्रियायै नमः। ॐ रमायै नमः। ॐ पद्ममालधरायै नमः। ॐ देव्यै नमः। ॐ पद्मिन्यै नमः। ॐ पद्मगन्धिन्यै नमः। ॐ पुण्यगन्धायै नमः। ॐ सुप्रसन्नायै नमः। ॐ प्रसादमुख्यै नमः। ॐ प्रभायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रायै नमः। ॐ चन्द्रसहोदर्यै नमः। ॐ चतुर्भुजायै नमः। ॐ चन्द्ररूपायै नमः। ॐ इन्दिरायै नमः। ॐ इन्दुशीतलायै नमः। ॐ आह्लादजनन्यै नमः। ॐ पुष्टे नमः। ॐ शिवायै नमः। ॐ शिवकर्यै नमः। ॐ सत्यै नमः। ॐ विमलायै नमः। ॐ विश्वजनन्यै नमः। ॐ दारिद्र्यनाशिन्यै नमः। ॐ पीतिपुष्करिण्यै नमः। ॐ शान्तायै नमः। ॐ शुक्लमायम्भरायै नमः। ॐ श्रियै नमः। ॐ भास्कर्यै नमः। ॐ बिल्वनिलयायै नमः। ॐ वरारोहायै नमः। ॐ यशस्विन्यै नमः। ॐ वसुन्धरायै नमः। ॐ उदाराङ्गायै नमः। ॐ अरिण्यै नमः। ॐ हेममालिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ श्रद्धायै नमः। ॐ श्रेण्यसौम्यायै नमः। ॐ शुभप्रदायै नमः। ॐ विपुलेक्ष्मगतानन्दायै नमः। तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ भूर्भुवः स्वः तस्य विदुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ॐ। దానికంటే కుంకుమ. ओम मंगल निराजनं समर्पयामि।